श्री ब्रह्मचारिणी स्तोत्रम् दधानाकर पद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यतभास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थितामुपनिषत् गीतापदानुत्तमाम् ओड्याणादिचतुर्विधोन्नतमः पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख रामोघतत्रयाभ्यर्चिताम् वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् हर्यक्षासनसंस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहुः मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् चातुर्युक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोःशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मुक्ताहारमनोहरां मुनिजना भीष्टामुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धामुग्धविभूषणां मुकरशयछाया तपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् डाकन्यादिभिरावृतां डमुर्निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनतास्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् नम्यां नम्रदिगेश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां निहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां
मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवम् भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकम् कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकम् दधानाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यतभास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम्। ओङ्काराम्बुजसंस्थितामुपनिषत् गीतापदानुत्तमाम् ओड्याणादिचतुर्विधोन्नतमः पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख रामोघतत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। हर्यक्षासनसंस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहुः मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। चातुर्युक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोःशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। मुक्ताहारमनोहरां मुनिजना भीष्टामुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धामुग्धविभूषणां मुकरशयछाया तपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। डाकन्यादिभिरावृतां डमुरनिध्वानप्रियां डामरीं डिम्भप्रार्थिमहेसुरादिजनतास्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। नम्यां नम्रदिगेश्वरीं नगसुतां
नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां निहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकं दधानाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यतभास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थितामुपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमः पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख रामोघतत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहुः मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोःशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टामुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डधनुजां मुक्तिप्रदां मोहिनीं मुग्धामुग्धविभूषणां मुकरशयछाया तपत्रामुमां
वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकन्यादिभिरावृतां डमुर्निध्वानप्रियां डामरीं डिम्भप्रार्थिमहेशुरादिजनतास्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगेश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां निहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकं दधानाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यतभास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थितामुपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख रामोघतत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रया सुरगणां हारावली भासुरां हा हा हूः मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्युक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं
चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोस् शूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धामुग्धविभूषणां मुकरशयछाया तपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकन्यादिभिरावृतां डमुर्निध्वानप्रियां डामरीं डिम्भप्रार्थिमहेशुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगेश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां निहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकम् दधानाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यतभास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थितामुपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख रामोघतत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं
श्रीब्रह्मचामुण्डिकां हर्यक्षासनसस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रया सुरगणां हारावलीभासुरां हा हा हू मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्युक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदुःशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकरशयछाया तपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकन्यादिभिरावृतां डमुर्निध्वानप्रियां डामरीं डिम्भप्रार्थिमहेशुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगेश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां निहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकम् दधानाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यतभास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओंकाराम्बुजसंस्थितामुपनिषत् गीतापदानुत्तमाम् ओड्याणादिचतुर्विधोन्नतमः पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख
रामोघतत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हा हा हूहु मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्युक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोःशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टामुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धामुग्धविभूषणां मुकरशयछाया तपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकन्यादिभिरावृतां डमुर्निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनतास्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगेश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां नीहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकं दधानाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यतभास्करसन्निभां त्रिनयनां वेदाननाब्जां
हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थितामुपनिषत् गीतापदानुत्तमाम् ओड्याणादिचतुर्विधोन्नतमः पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख रामोघतत्रयाभ्यर्चिताम् वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहुः मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्युक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोःशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टामुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धामुग्धविभूषणां मुकरशयछाया तपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकन्यादिभिरावृतां डमुर्निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनतास्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगेश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां नीहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकं दधानाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता
नमस्तस्यै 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 नमो नमः। वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यतभास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थितामुपनिषत् गीतापदानुत्तमाम् ओड्याणादिचतुर्विधोन्नतमः पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख रामोघतत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहुः मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्युक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोःशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टामुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धामुग्धविभूषणां मुकरशयछाया तपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकन्यादिभिरावृतां डमुर्निध्वानप्रियां डामरीं डिम्भप्रार्थिमहेसुरादिजनतास्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां नीहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवं भूतप्रेतपिशाचमोहनकरं
सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकं दधानाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यतभास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थितामुपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख रामोघतत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रया सुरगणां हारावलीभासुरां हा हा हूः मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्युक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोःशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टामुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धामुग्धविभूषणां मुकरशयछाया तपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकन्यादिभिरावृतां डमुर्निध्वानप्रियां डामरीं डिम्भप्रार्थिमहेशुरादिजनतास्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगेश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां निहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां
मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकम् दधानाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यतभास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम्। ओङ्काराम्बुजसंस्थितामुपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमः पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख रामोघतत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां। ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां। हर्यक्षासनसंस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रया सुरगणां हारावली भासुरां हा हा हूः मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां। चातुर्युक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोःशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां। मुक्ताहारमनोहरां मुनिजना भीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकरशयछाया तपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां। डाकन्यादिभिरावृतां डमुर्निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां
डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगेश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां निहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवम् भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकं दधानाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यतभास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थितामुपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख रामोघतत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रया सुरगणां हारावली भासुरां हा हा हूः मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्युक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोस् शूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना
भीष्टामुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धामुग्धविभूषणां मुकरशयछाया तपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकन्यादिभिरावृतां डमुर्निध्वानप्रियां डामरीं डिम्भप्रार्थिमहेसुरादिजनतास्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां निहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकम् दधानाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यतभास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थितामुपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमः पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख रामोघतत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहुः मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां
वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्युक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोःशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टामुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धामुग्धविभूषणां मुकरशयछाया तपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकन्यादिभिरावृतां डमुर्निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनतास्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगेश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां नीहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकं दधानाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यतभास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थितामुपनिषत् गीतापदानुत्तमाम् ओड्याणादिचतुर्विधोन्नतमः पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख रामोघतत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां
ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रया सुरगणां हारावली भासुरां हा हा हू मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्युक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदूशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टामुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धामुग्धविभूषणां मुकरशयछाया तपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकन्यादिभिरावृतां डमुर्निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनतास्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगेश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां निहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकं दधानाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उज्जलभास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओंकारां
पदाम्बुजसंस्थितामुपनिषत् गीतापदानुत्तमाम् ओड्याणादिचतुर्विधोन्नतमः पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख रामोघतत्रयाभ्यर्चिताम् वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् हर्यक्षासनसंस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहुः मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् चातुर्युक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोःशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मुक्ताहारमनोहरां मुनिजना भीष्टामुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धामुग्धविभूषणां मुकरशयछाया तपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् डाकन्यादिभिरावृतां डमुर्निध्वानप्रियां डामरीं डिम्भप्रार्थिमहेसुरादिजनतास्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां निहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकम् दधानाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलां चाक्षमालां च पानपात्रां सिताम्बुजां बिभ्रतीं रक्तवसनां
करण्डमकुटान्वितां प्रेतासनां समरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यतभास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदामचषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेतिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थितामुपनिषत् गीतापदानुत्तमाम् ओड्याणादिचतुर्विधोन्नतमः पीठादिरूढां शिवाम् ओजोदीप्तरविन्दवहनिमुख रामोघतत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां ब्रह्मेन्द्राग्निमुखामरेडितपदां ब्रह्मां सजातां बृहत् शूलप्रोतनिशुम्भदैत्यहृदयां ब्रह्मादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुखा गस्तादिपूज्यां हठात् कारध्वस्तबलोच्छ्रया सुरगणां हारावलीभासुरां हा हा हूः मुखे स्तुतां हुतवः ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्युक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्लहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोःशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टामुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धामुग्धविभूषणां मुकरशयछाया तपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां डाकन्यादिभिरावृतां डमुर्निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनतास्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तेश्वरवाक्प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगेश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तैष्टदां नीहारेशसधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमाकरां मरालोद्वहां मायामाधवसोदरीं मकरच्छायां मनोदूरगां मान्यां महिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुवं भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेक्तारकम्